हरि ओं। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां व्रतमध्यामस्ति नादप्रबोधिनीं श्रियं देवी उपक्वये श्रीर्मा देवी च शताम् कांसोऽस्मितां हिरण्यः प्राकारामाद्राञ्ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्ठामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां द्वावृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षो च बिल्वः तस्य फलानि तपसानुधन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखकीर्तिश्च मनिना सह प्रातुर्भूतोऽस्मिराश्रेष्मिन् कीर्तिमृद्धिं ददातु मे चक्षुपासामलाञ्ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अबोधिमसमृद्धिं च सर्वाण्यण्णुत मे गृहात् गन्धद्वारान्दुरादर्शां नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियं मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य महिश्रीश्रयतां यशः कर्दमेन प्रजा भूता महि सम्भवकर्दमात् श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु सिघ्यानि चिक्लीतव समे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यःकरणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभोजं गावो दास्योष्वान् विन्देयं परुषानहम् पद्मप्रिये पद्मनि पद्महस्ते पद्मालये पद्मलदाय दाक्षी विष्णुप्रिये विष्णुमनोदकोले तत्पादं महितं यदस्व ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ हरिः ॐ।